ॐ श्रीपरमात्मने नमः श्रीमद्भगवद्गीता अथ सप्तमोऽध्यायः ज्ञानविज्ञानयोगः श्रीभगवानुवाच मय्या सप्तमनाः पार्थ योगैर्युञ्जन्मदाश्रयः असंशयं समग्रं माम् यथा ज्ञास्यसि तच्छृणु ज्ञानं देहं स विज्ञानम् इदौ वक्ष्यां यशेषतक यज्ञात्वानेकभूयोऽन्यत् ज्ञातव्यमवशिष्यते मनुष्याणां सकस्रेषु कश्चिद्यतति सिद्धये यततामपि सिद्धानाम् कश्चिन्ना वेति तत्पतः भूमिरापानलो वायुः कं मनो बुद्धिरेव च अहङ्कार इति मे भिन्ना प्रकृतिरष्ठधा अपरे यमि च यमितस्त्वन्यां प्रकृतो विद्धि मे परां जीवभूता महाबाहो ययदे यये ययेदन्धार जगत। जगत् एतद्योनी भूतानि सर्वाणीत्युपधारय अहङ्कृत्स्नस्य जगतः कभवः फलयस्तथा मत्तः परतरन् किञ्चिदस्ति धनञ्जय मयि सर्वमिदं प्रोतं सूत्रे मणिगणायिव रसो हमप्सु कौन्तेय प्रभास्मि शशिसूर्ययो प्रणवः सर्ववेदेषु शब्द के पौरुषनृषु पुण्यो गन्धः पृथिव्यां च तेजश्चास्मि विभावसौ जीवनं सर्वभूतेषु तपश्चास्मि तपस्विषु मां सर्वभूतानां विद्धिपातसनातनम् बुद्धिर्बुद्धिमतामस्मि तेजस्तेजस्विनामकं फलं बलं बलवतां चाकं कामरागविवर्जितम् धर्माविरुद्धो भूतेषु कामोऽस्मि भरतर्षभ ये चैव सात्तिका भावाः राजसास्तामसाश्च ये मत्त एवेति तान् विद्धि नत्वहन्तेषु ते मयि त्रिभिर्गुणमयै भा त्रिभिर्गुणमयैर्भावैः सर्वमिदं जगत् मोहितन्नाभिजानाति मामे मामेभ्यः परमव्ययम् दैविशेषगुणगुणमयी मम माम मम दुरत्यया मामेव ये प्रपद्यन्ते मायामेतां तरन्ति ते दुष्कृतिनो दुश्, मूढाः प्रपद्यन्ते न राधमा मययापकृतज्ञानाः आसुरं भावमाश्रिताः चतुर्विधा भजन्ते मां ज्ञानास्तुतिनोऽर्जुन आर्तो जिज्ञासुरार्थार्थी ज्ञानी च भरतर्षभ तेषां ज्ञानी नित्ययुक्तः एकभक्तिर्विशिष्यते प्रियो हि ज्ञानिनो स च मम प्रियः उदाराः सर्वये वैते ज्ञानीत्वात्मैव मे मतम् आस्थितस् सहि सहि युक्तात्मा मामेवानुत्तमा गतिं बहूनां जन्मनामन्ते ज्ञानवान् मां प्रपद्यते वासुदेवः सर्वमिति समःत्मासु दुर्लभ कामैस्तैर्कामैस्तैर् कृतज्ञानाः का, प्रपद्यन्तेन्यदेवताः तन् तन्नियममास्थाय प्रकृत्या नियतास्वयाः नियताश्वया नियतास्वयाः नियताश्वया नियतास्वया, यो यो यायन् यान्तनुं यान्तनुं भक्तः श्रद्धयार् श्रद्धयार्चितुमिच्छति तस्य तस्याचलां तस्या, श्रद्धा तामेव विदधाम्यकम् सतया श्रद्धया युक्त तस्याराधनमीहते लभते चततः कामान् मयैव विहितान् हितान् देवान् देवयजो यान्ति मद्भक्ता यान्ति मामपि अव्यक्तौ व्यक्तिमापन्नं मन्यते मामभूतयः माम बुद्धयः परं भावमजानन्तः मम मा ममा ययमनुत्तमं नाहं प्रकाशः सर्वस्य योगमाया समावृतः मूढो यन्नाभिजानाति लोको माम मामजमव्ययं वेदाहं समतीतानि वर्तमानानि चार्जुन भविष्याणि च भूतानि मातु इच्छाद्वेषसमुत्थेन द्वन्द्वमोगेन भारत सर्वभूतानि सम्मोघम् सर्गे यान्ति परन्तप येषां त्वन्तगता गतं पापं जनानां पुण्यकर्मणां ते निर्थ भजन्ते ते मां दृढौ व्रताः जरामरणमोक्षाय मामाश्रुत्य यतन्ति ये ते ब्रह्मतद्विधि कृत्स्नम् अध्यात्मं कर्म चाखिलम् साधिभूताधिदैवं माम् दियज्ञञ्चये विदुः प्रयाणकालेशि च माम् ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्याया योगशास्त्रे श्रीकृष्णार्जुनसंवादे ज्ञानविज्ञानयोगो नाम सप्तमोऽध्यायः सर्वधर्मान् परित्यज्य मामेकं शरणौ व्रज अहन्त्वा सर्वपापेभ्यः मोक्षयेष्यामि मा शुचक ॐ श्रीपरमात्मने नमः अथ अष्टमोऽध्यायः अक्षरब्रह्मयोगः अर्जुन उवाच किं तद्ब्रह्म किमध्यात्मं किं कर्म पुरुषोत्तम अधिभूतम् च किं प्रोक्तम् अधिदैवं किमुच्यते अधियज्ञम् कथं कोत्र देहेस्मिन्मधुसूदन प्रयाणकाले च कथम् नियोऽसि नियतात्मभिः श्रीभगवानुवाच अक्षरं ब्रह्म परमं स्वभावोऽध्यात्ममुच्यते भूतभावो भूतभावोद्भवकरः विसर्गः कर्मसंज्ञक अधिभूतं क्षरो भावः पुरुषश्चाधिदैवतम् अधियज्ञोऽह पात्र देहे देहभृतावर अन्तकाले च मामेव स्मरन् मुक्त्वा कलेवरम् यः प्रयाति समद्भावम् यतिनास्त्यत्र संशयत यय्यौ वापि स्मरन् भावम् त्य त्यज्य त्यज त्यजत् त्यजत्यन्ते कलेवरं तन्तमेवैति कौन्तेय सदा तद्भावभावितक तस्मात् सर्वेषु कालेषु मामनुस्मरयुध्य च युध्य च मय्यर्पितमनो बुद्धिः मामेवैष्यस्य संशयम् अभ्यासयोगयुक्तेन चेतसा नान्यगामिना परमं पुरुषं दिव्यं याति पार्थानुचिन्तयन् <coughs> कविं पुराणमनुशासितारम् अणोरणीया समर् समनुस्मरेद्य सर्वस्य धातारमचिन्त्यरूपम् आदित्यवर्णन्तमसः प्रशस्ता परस्तात् <coughs> प्रयाणकाले मनसाचलेन भक्त्या युक्तो योगबलेन चैव भ्रुवोर्मध्ये प्राणमावेश सम्यक् सतं परं पुरुषमुपैति दिव्यम् यदक्षरौ वेदविदो वदन्ति विशन्ति यद्यतयो वीतरागाः यदिच्छन्तो ब्रह्मचर्यं चरन्ति तत्ते पदं सङ्ग्रहेण प्रवक्ष्ये सर्वद्वाराणि संयम्य मनोहृदि निरुध्य च मूर, यात्मनः प्राणम् आस्थितो योगधारणाम् ओमिक्येकाक्षरं ब्रह्मनुस्मरन् यः प्रयाति यः प्रयात्यजन्तेऽहं सयाति परमाङ्गतिम् अनन्यचेताः सततं यो मां स्मरति नि, नित्यशक तस्याहं सुलभः पार्थ नित्ययुक्तस्य योगिनक मामुपेत्य पुनर्जन्म दुःखालयमशाश्वतम् नाम्नुवन्ति महात्मानक संसिद्धिं परमाङ्गताः भुवनाल्लोकाः पुनरावर्तिनोऽर्जुन मामुपेत्य तु कौन्तेय पुनर्जन्म न विद्यते सहस्रयुगपर्यन्तम् अहर्यद्ब्रह्मणो विदुः रात्रियुगसहस्रान्ताम् तेहो हो रात्रविदो जनाः अव्यक्ताद् व्यक्तयः सर्वाः प्रभवन्त्यरागमे रात्र्यागमे प्रलीयन्ते तत्रैवाव्यक्तसंज्ञके भूतघ्रामस एवायम् भूत्वा भूत्वा प्रलीयते रात्र्यागमे वशः पार्थ त्यहरागमे परस्तस्मातु भावोऽन्यो व्यक्तो व्यक्तात्सनातनः यस्य सर्वेषु भूतेषु नश्यत्सु न विनश्यति अव्यक्तोक्षर इत्युक्तः तमाहु परमा गतिं प्राप्य न निवर्तन्ते तद्धामपरमम् मम पुरुषस्स परः पार्थ भक्त्या लभ्यस्त्वनन्यया यस्यान्तस्थानि भूतानि येन सर्वमिदन्ततम् यत्र काले त्वनावृत्तिम् आवृतिम् चैव योगिनः प्रयाता यान्ति तम् कालम् वक्ष्यामि भरतर्षभ अग्निर्ज्योतिरह शुक्लः षण्मासा उत्तरायणम् तत्र प्रयाता गच्छन्ति ब्रह्मब्रह्मविदो जनाः धूमे रात्रिस्तथा कृष्णः षण्मासा दक्षिणायनम् तत्र चान्द्रमसञ्ज्योतिः योगी प्राप्य निवर्तते शुक्लकृष्णे गतीह्येते जगतः मते एकया अन्यया वर्तते पुनः नैते सृती पार्थजानन् योगी मुह्यति कश्चन कश्चन तस्मात् सर्वेषु कालेषु योगयुक्तो भवार्जुन वेदेषु यज्ञेषु तपःसु चैव दानेषु यत् पुण्यफलम् प्रदिष्टम् अत्येति तत्सर्वमिदौ विदित्वा योगी परं स्थानमुपैति चाद्यम् ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्याया योगशास्त्रे श्रीकृष्णार्जुनसंवादे अक्षरब्रह्मयोगो नाम अष्टमोऽध्यायः <coughs> सर्वधर्मान् परित्यज्य मामेकं शरणौ व्रज अहं त्वा सर्वपापेभ्यः मोक्षयिष्यामि मा शुचक ॐ श्रीपरमात्मने नमः अथ नवमोऽध्यायः राजविद्या राजगुह्ययोगः श्रीभगवानुवाच इदं तु ते गुह्यतमं प्रवश्या प्रवश्यां यनसूयवे ज्ञानौ विज्ञानसहितं यज्ञात्वा मोक्ष्यसे शुभात् राजविद्याराजगुह्यं पवित्रमिदमुक्तमं। पवित्रमिदमुत्तमम् प्रत्यक्षावगमन् धर्म्यम् सुखं कर्तुमव्ययम् अष्टदधानाः पुरुषाः धर् धर्मस्यास्य परन्तप अप्राप्यमान् मृत्युसंसारवर्त्मनि मया तदमिदं सर्वं जगदव्यक्तमूर्तिना मत् मत्स्थानि सर्वभूतानि न चाखण्ष्वस्थितः न च मत्स्थानि भूतानि पश्य मे योगमैश्वरम् च भूतस्थः ममात्मा भूतभावनक यथाकाशस्थितो नित्यं वायुः सर्वत्र गोमगान् तथा सर्वाणि भूतानि उपधारय। सर्वभूतानि कौन्तेय प्रकृति यान्ति मामिकां कल्पक्षये पुनस्तानि कल्पादौ विसृजाम्यकम् प्रकृतिं स्वामवष्टभ्यः वष्टभ्य विसृजामि पुनः पुनः भू थू, भूतग्राममिमं कृत्स्नम् अवशं प्रकृतिर्वशात् न च मान्तानि कर्माणि निबध्नन्ति धनञ्जय उदासीनवदासीनम् असक्तन्तेषु कर्मसु मया द्यक्षेण प्रकृतिः श्रूयते स चराचरम् हेतुनानेन कौन्तेय जगत् विपरिवर्तते <coughs> अवजानन्ति मानुषीं तनुमाश्रितम् परं भावमजानन्तः मम भूतमकेश्वरं मोघाशामोघकर्माणक मोगा मोघज्ञाना विचेतसख राक्षसीमासुरीं चैव प्रकृतिं महात्मानस्तु मां पार्थ देवीं प्रकृतिमाश्रिताः भजन्त्यनन्यमनसः भूतादिमव्ययम् सततं कीर्तयन्तो माम् यतन्तश्च दृढव्रताः नमस्यन्तश्च मां भक्त्या नित्ययुक्ता उपासते ज्ञानयज्ञेन चाप्यन्ये यजन्तो मामुपासते एकत्वेन पृथक्त्वेन बहुधा विश्वतोमुखम् अहं क्रतुरह स्वाधा क्रतुरहैयज्ञः हमह मन्त्रो <coughs> हमहमे वाद्यम् अहमग्निरहं कुतम् पिताहमस्य जगतः कता धाता पितामहः वेद्यत्रमोङ्कारसामयजुरेव च गतिर्भर्था प्रभुः साक्षी निवास शरणं सुहृत् प्रभवः प्रलयस्थानं निधानं बीजमव्ययम् तपां यकमकौ वर्षम् निगृह्णां युत्सृजामि च चैव मृत्युश्च सदसच्चाहमर्जुन <coughs> त्रैवेद्या मां सोपमाः पूतपापाः यज्ञैरिष्ट्वा सर्वगतिम् ते पुण्यमासाद्य सुरेन्द्रलोकम् अश्नन्ति दिव्यान्ति विदेव भोगान् स्वर्गलोकौ विशालम् क्षीणे पुण्य मर, मर्त्यलोकौ विशन्ति एवं धर्ममनुप्रपन्नाः गतागतं कामकामालभन्ते अनन्यश्चिन्तायन्तो मां ये जनाः पर्युपासते तेषां नित्यभियुक्तानां योगक्षेमं वहाम्यहं ये प्राप्यन्यदे ये प्राप्यन्ये देवताभक्ता ये येऽ्यनन्यते देव देवता भक्ताः यजन्ते श्रद्धयान्विताः तेऽपि मामेव कौन्तेय यजन्त्यविधिपूर्वकम् अहम् कि सर्वयज्ञाना भोक्ता च प्रभुरेव च नातु मामभिजानन्ति तत्त्वेनातस्तश्च श्च वन्ति ते दे यान्ति देवव्रता देवा यान्ति पितृव्रताः भूतानि यान्ति भूते यान्ति मध्याजिनोऽपि माम् पत्रम् पुष्पम् फलन्तोऽयम् यो मे भक्त्या प्रयच्छति तदहम् भक्त भक्त्युपहृतम् अश्नामिप्रयतात्मनः यत्करोषि यदश्नासि यज्जुहोषि यत तदासि यत् यत्तपस्यसि कौन्तेय तत्कृणुष्पमदर्पणम् शुभाशुभफलैरेवम् मोक्ष्यसे कर्मबन्धनैः संन्यासयोगयुक्तात्मा विमुक्तो मामुपैष्यसि समोहं सर्वभूतेषु न मे द्विष्योऽस्ति न प्रियः ये भजन्ति तु मां भक्त्या मयिते तेषु चाप्यघम् पि चेस्तु धुराचारः भजत्येमामनन्यभाक् साधुरेव समन्तव्यः सम्यग् व्यवसितो हि सख क्षिप्रं भवति धर्मात्मा शश्वच्छान्ति निगच्छति कौन्तेयप्रतिजानीहि न मे भक्तः प्रणश्यति मां किर्थ व्यपाशित्य येऽपि स्युःपापयोपयोनयः स्त्रियो वैश्यास्तथा शूद्राः तेऽपि यान्ति पराङ्गतिं किं पुनर्ब्रह्मणाः पुण्याः भक्ताः राजर्षय यस्तत राजर्ष, यस्तथा अनित्यमुखल् अनित्यमसुखल्लोकम् इमं प्राप्य भजस्व मां मन्मना भवमद्भक्तः मध्याचिमान्नम मामे मासि युक् युक्तैवम् आत्मानं मत्परायणः ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्याया योगशास्त्रे राजविद्या राजविद्याराजगुह्ययोगो नाम नवमोऽध्यायक सर्वधर्मान् परित्यज्य मामेकं शरणौ व्रज अहंत्वा सर्वपापेभ्यः मोक्षयिष्यामि मा शुचक ॐ श्रीपरमात्मने नमः अथ दशमोऽध्यायः विभूतियोगः भूय एव महाभागो शृणु मे परमौ वचः ये यत्तेकं प्रीयमाणाय वक्ष्यामि हितकाम्यया न मे विदु प्रभवन् प्रभवन्न महर्षयः अहमादिर्घिदेवानां महर्षीणां च सर्वशगमा <coughs> मजमनादिं च ति लोकमहेश्वरम् असं अहम् असं सर्वपापै प्रमुच्यते बुद्धिर्ज्ञानमसं मोहक क्षमासत्यन्तमशमः सुखं दुःखं भवा भवो भावक भयं चाभयमेव च अहिंसा तपो दानै यशो यशक भवन्ति भावा भूतानां मत्त एव पृथग्विदाः पृथग्विदा विधाः सप्तपूर्व तत्मारो मनवस्तथा मद्भावा मानसा जाताः एषा लोक इमाः प्रजाः एत एता विभूतियोगञ्च मम यो वेति तद्वतः सोऽविकम्पेन योगेन युध्यते नात्र संशयग मतः सर्वं प्रवर्तते इति मत्वा भजन्ते माम् मच्चित्ता मत्कतप्राणाः बोधयन्तः परस्परम् कथयन्तश्च माम् नित्यम् तुष्यन्ति च तुष्यन्ति च रमन् मन्ति मन्ति च मन्ति च भजतां, सततयुक्तानाम् भजताम् प्रीतिपूर्वकम् ददामि बुद्धियोगन्तम् येन मामुपयान्ति ते नुकम् पार्थम् अहमज्ञानमः नाशयाम्यात्मभावास्थः ज्ञानदीपेन भास्वत अर्जुन उवाच परं ब्रह्म परं धाम पवित्रम् भवान् भवान् पुरुषं चाश्वतं दिव्यम् आदिदेव मजौ विभुम् आहुस्त्वाम् मृषयः सर्वे देवर्षि देवर्षिर्नारदस्तथा आस्तितो देवनो देवलो व्यासः स्वयञ्चैव ब्रवीषि मे सर्वमेतद्दृढौ दृड् सर्वमेतद्धृतं मन्ये यन्मा वदसि केशव न हि ते भगवन्व्यक्तिं विदुर्देवानतानवाः स्वयमेवात्मनात्मानं ते तत्मं पुरुषोत्तम भूतभावनभूतेश देव जगत्पते वक्तुमर्हस्य शेषेण दिव्याह्यात्मविभूतयक या याभिर्विभूतिभिर्लोकान् इमान् त्वं व्याप्य तिष्ठसि कथौ विद्यामकं योगिन् वां सदा परिचिन्तयन् केषु केषु च भावेषु कि चिन्त्योऽसि भगवन्मया विस्तरेणात्मनो योगम् विभूतिंच च जनार्दन भूयः कथ भूयः कथय्यतृप्तिर्हि शृण्वतो नास्ति मे मृतं श्रीभगवानुवाच अन्तते कथयिष्यामि दिव्या ह्यात्मविभूतयग प्रधान्यतः पुरुश्रेष्ट नास्त्यन्यो विस्तरस्य मे अगमात्मगूढाकेश सर्वभूताशयस्तितग अकमादिश्च मध्यञ्च च भूतानात्मन्त एव च आदित्यानामकौ विष्णुः ज्योतिषां रवि रविरंसुमान्चिचिर्मर्तु मरिचिर्मरुतामस्मि नक्षत्राणामहं शशि वेदानां सामवेदोऽस्मि देवानामस्मि वासवः इन्द्रियाणां मनश्चास्मि भूतानामस्मि चेतना रुद्राणां शङ्करश्चास्मि पेतोषो यक्षरक्षसां वसूनां पावकश्चास्मि मेरुशिखरिणामहम् पुरुषोध सा पुरुषोदशाञ्च मुख्यं मां वेद्धे पार्थ वेद्धिः पार्थ बृहस्पतिं सेनानीनामहं स्कन्दः सरसामस्मि सागरः मकर्षीणा भृगरहम् गिरामस्न्येव गिरामस् एकमक्षरं यज्ञानां जपयज्ञोऽस्मि स्थावराणां हिमालयः अश्वत्थः सर्ववृक्षाणां देवर्षीणाञ्च नारदः गन्धर्वाणां चित्ररथः सिद्धानां कपिलो मुनिः उच्चैशवसमश्वानाम् ि मामृतोद्भवम् ऐरावदङ्गजेन्द्राणां नराणां च नराधिपम् आयुधानामगज्रं धेनुनामस्मि कामधुक् प्रजनश्चास्मि गन्तर्प सर्पाणामस्मि वासुकिः अनन्तश्चास्मि नागानां वरुणो यादशामहं पितॄणामर्यमा चास्मि यमसंयमतामघम् प्रह्लादश्चास्मि दैत्यानां कालः मृगाणां च मृगेन्द्र मृगेन्द्रोऽ वैनते यश्च पक्षिणां पवनः पवतामस्मि रामशस्त्रभृतां भृतामहं चक्षाणामकरश्चास्मि स्त्रो स्तोतसामस्मि जाह्नवी सर्गाणां सर्गाणा मा सर्गाणामादिरन्तश्च मद्यं च मद्यं चैवाकमर्जुन अध्यात्मविद्याविद्यानाम् वादप्रवदतामहम् अक्षराणामकात्मकारोऽस्मि द्वन्द्वस् सामसिकस्य च क्षयः कालकधाताहौ विश्वतोमुखः मृत्युस्सर्वहरश्चाकम् उद्भव उद्भवस्य भविष्यताम् कीर्तिश्रीवाक्यनारीणाम् समृतेर्मेध नारीणां स्मृतिर्मेद स्मृतिर्मेधाधृति क्षमा बृहत्सामतथा साम्नां गायत्री चन्दसामघं मासानां मार्गशीशोकम् ऋतूनां कुसुमाकरक द्यूतञ्छलयतामस्मि तेजस्तेजस्मि नामकं जयोऽस्मि व्यवसायोऽस्मि सत्त्वं सत्त्ववतामघं कृष्णीनां वासुदेवोऽस्मि पाण्डवानां धनञ्जयक मुनीनामप्यहो व्यासकीनामुशना कविः दण्डो दमयतामस्मि तेजस् नितिरस्मि जिगीषताम् मौनञ्चैवास्मि गुह्यानां ज्ञानं ज्ञानवतामहम् यच्चापि सर्वभूतानाम् बीजन्तदकमर्जुन न तदस्ति विना यत् स्यात् मया भूतञ्च राचरम् मम दिव्यानां विभूतीनाम् परन्तप एष तु देशतः प्रोक्तः या यद्यद्विभूतिमत्सत्त्वं श्रीमदूर्जितमेव वा तत्तदेवावगच्छत्वं मम तेजोंशसम्भवम् अथवा बहुनैतेन किवार्जुन पिष्टभ्याकमिदं कृत्स्नम् एकाङ्क्षेण स्थितो जगत् ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्याया योगशास्त्रे श्रीकृष्णार्जुनसंवादे विभूतियोगो नाम दशमोऽध्यायक सर्वधर्मान् परित्यज्य मामेकं शरणौ व्रज अहं त्वा सर्वपापेभ्यः मोक्षयिष्यामि मा शुचग ॐ श्रीपरमात्मने नमः अथ एकादशोऽध्यायः विश्वरूपदर्शनयोगः अर्जुन उवाच मदनग्रहाय परमं गोह्यमाध्यात्मसंहितम् ए त्वयोक्तौ वचस्तेन मोहयौविगतो मम हवाप्ययौ हि भूतानाम् श्रुतौ विस्तरशोमया त्वत्थः पत, त्वत्थः कमलपत्राक्ष माहात्म्यमपि चाव्ययम् एवमेतद्यता तत्त्वम् आत्मानं परमेश्वर द्रष्टुमिच्छामि ते रूपम् ऐश्वरम् पुरुषोत्तम मन्यते यदि तच्छक्यम् मया द्रष्टुमिति प्रभो योगेश्वर ततो मे त्वम् दर्शयात्मानमव्ययम् श्रीभगवानुवाच पश्य मे पार्थरूपाणि शतक्षोथ सहस्रशक नानाविधानि दिव्यानि नानावर्णाकृतीनि च पश्यादित्यान् वसून् रुद्रान् अश्विनौ मरुतस्तथा यदृष्टपूर्वाणि पश्याश्चर्याणि भारत इहैकस्थन् जगत्कृत्स्नम् पश्याद्यसचराचरं मम देहे गुढाकेश यच्चान् न तु मां शक्यसे द्रष्टुम् अनेनैव स्वचक्षुषा दिव्यं तदमिते चक्षुः पश्य मे योगमैश्वरम् सञ्जय उवाच एवमुक्त्वा ततो राजन् महायोगेश्वरो हरिः दर्शयामास पार्थाय परमं रूपमैश्वरम् अनेकवक्त्रनयनम् अनेकाद्भुतदर्शनम् अनेकदिव्याभरणम् दिव्यानेकोद्यतायुधम् दिव्यमाल्याम्बरदरम् दिव्यगन्धानुलेपनं सर्वाश्चर्यमयन्त्येवम् अनन्तो विश्वतो मुखम् दिवि सूर्यसहस्रस्य भवेद्युगपदुत्थिता यदि भास् सदृशी सा स्यात् भासस्तस्य तत्रैकस्थं जगत्कृत्स्नम् प्रविभक्तमनेकधा अपश्यद्देवदेवस्य शरीरे पाण्डवस्तदा ततस, विस्मयाविष्टक हृष्टरोमाधनञ्जयक <coughs> <coughs> प्रणं शिरसा देवं कृताञ्जलिरभाषत अर्जुन उवाच पश्यामि देवांस्तव देव देहे सर्वांस्तथाभूतविशेषसङ्घां ब्रह्म, ब्रह्माण ब्रह्माणमीशं कमलासनस्थं ऋशींश सर्वानुरगांश्च दिव्या अनेकबाहूदरवक्त्रनेत्रम् पश्यामि त्वान् सर्वनोऽनन्तरूपम् सर्वतोऽनन्तरूपम् नान्तमध्यन्न पुनस्तवादिं पश्यामि विश्वेश्वर विश्वरूप करीडिनन् गदिनं चक्रिणं च तेजोराशिं सर्वतो दीप्तिमन्तम् पश्यामि त्वान् समन्तात् ीप्तानलार्कद् युधिमप्रमेयं त्वमक्षरं परमौ वेदितव्यम् त्वमस्य विश्वस्य परन्निधानम् मम व्यय शाश्वतधर्मगुप्ता सनातनस्त्वं पुरुषो मतो मे अनन्तबाहुं शशिसू शशि शशिसूर्यनेत्रम् पश्यामि त्वां दीप्तहुताशवक्त्रम् स्वतेजसा विश्वमिदन्तपन्तम् द्यावापृथिव्योरिदमन्तरं हि व्याप्तन्त्ववै दिशश्च सर्वाः ृष्माद्भुतं वेदम् लोकत्रयं प्रव्यथितं मकात्मन् अमिख्यित्वां सुरसङ्गा विशन्ति केचिद्भीता प्राञ्जलयो गृह्णन्ति स्वस्तीत्युक्त्वा महर्षिसिद्धसङ्घाः स्तुवन्ति स्तुवन्ति स्तुतिभिः पुष्कलाभिः रुद्रादित्या वसवो ये च साध्याः विश्वेष्विनौ विश, मरुतश्चोष्मपाश्च गन्धर्भयक्षासुरसिद्धसङ्गाः वीक्षन्ते विस्मिताश्चैव सर्वे रूपं महत्ते महाबाहो बहुबाहुरुपादम् बहुदरं बहुद्रंष्टाकरालं दृष्ट्वा लोकाः प्रव्यस्थितास्तथाहं नभस्पृशन् दीप्तमनेकवर्णम् व्याताननन्दीप्तविशालनेत्रम् दृष्ट्वा किम् प्रव्यस्थितान्तरात्मा धृतिन्न धृतिन्न विन्दामि क्षमं च विष्णो द्रंष्ट्राकरा च ते मुखानि दृष्ट्वैव कालानले दृष्ट्वैव कालानलसन्निभानि न जानेन लभे च शर्म ब्रसीद देवेश जगन्निवास अमिश्चत्वां धृद्रराष्ट्रस्य पुत्राः सर्वे सहैवाव वनिप्पल सर्वे सहैवा वनि वनीपालसंगैः भीष्मो द्रोणस सखास्मदीयैरपि योधमुख्यैः वक्त्राणि ते त्वारमाणाविशन्ति त्रंशाकरालानि भयानकानि केचिद्विलग्ना दशान्तरेषु सन्दृश्यन्ते चूर्णितैरुत्तमाङ्गैः यथा नदीनाम् बखवों भुवे बहवो भुवे गाः समुद्रमेवाभिमुखा द्रवन्ति तथा तवामि नरलोकवीराः विशन्ति वक्त्राण्यभिज्वलन्ति यथा प्रदीपन् यदा प्रदीप्तन् ज्वलनन् पतङ्गाः विशन्ति नाशाय नाशाय विशन्ति लोकाः तवापि वक्त्राणि वेगा, देलिक्यस, ग्रसग्रसमानसमन्तात् ग्रस, ग्रस लोकान् समग्रान् ज्वलद्भिः जगत्समग्रतपन्ति विष्णो आख्या किमेको भवान् भवान्ग्ररूपक नमोऽस्तु ते देववरप्रसीद। विज्ञातुमिच्छामि भवन्तमाद्यम् न हि प्रजानामि तव प्रवृत्तिम् श्रीभगवानुवाच आलोस्मि लोकक्षयकृत्प्रवृद्धः लोकान् समाहर्तुमिह प्रवृत्तः ऋतेपित्वान्न भविष्यन्ति सर्वे याः प्रत्यनिकेषु योधाः तस्मात्त्वमृत्युष्ट यशो लभत्स्व चित्वा शत्रून्घुङ्कराज्यम् समृद्धम् मयैवेति निगताः पूर्वमेव निमित्तमात्रं भव सव्यसाचिन् द्रोणञ्च भीष्मं च जयत्रथञ्च कर्णन् तथान्यान् अपि योधवीरान् मया हतां स्वजन् मया हता मया हतां रणे रणे सपत्नान् सञ्जय उवाच एतच्छ्रुत्वा वचनं केशवस्य कृताञ्जलिर्बेपमानः किरीटी नमस्कृत्वा भूय एवाह कृष्णम् भीतभीतः प्रणम्य अर्जुन उवाच स्थाने कृषिकेश तव जगत् प्रहृष्यत् यनुरज्यते च रक्षाम्सि भीतानि दिशोद्रवन्ति सर्वे नमस्यन्ति च सिद्धसंघाः संघाः तस्माचतेन नम कस्माचतेन नमೀರनमहात्मन् गरी गरीयसे ब्रह्मणोऽप्यादिकर्त्रे अनन्तदेवेश जगन्निवास त्वमक्षरं सदस तत्परैयत् त्वमादित्वपुरु ममा त्वमादिदेवः पुरुषः पुराणक निधानम् एतासि वेद्यं च परञ्च दाम त्वया तत्त्वविश्वमनन्तरूप वायुर्वायुर्यमोऽग्निर्वरुणः वाय। शशाङ्कः प्रजापतिस्त्वाम् प्रपितामहश्च नमो नमस्तेऽस्तु सहस्रकृत्वः पुनश्च भूयोऽपि नमो नमस्ते पुरस्ताध नमः पुरस्ता नमोऽस्तु ते सर्वत एव सर्वे

जानतामहिमानन्तवेदं वेदम् मया प्रमादात् प्रणयेन वापि यच्चवहासार्थमसत्कृतोऽसि विहारक्षय्यासनभोजनेषु एको तवाप्यच्युत तत्समक्षम् तत्क्षामये त्वामहमप्रमेयम् पितासि लोकस्य चराचरस्य त्वमस्य पूज्यश्च गुरुर्गरीयान्त्यभ्यधिक्रतो लोकत्रये प्राप् लोकत्रये प्राप, प्रतिमप्रभावः तस्मात् प्रणम्य प्रणिदायकाय प्रसादये त्वा पुत्रस्य सखेव सख्युः प्रियः यार्यसि देव सोढुम् अदृष्टपूर्वम् हृषितोऽस्मि दृ दृष्ट्वा भयेन च प्रव्यथितं मनो मे तदेव मे दर्शया प्रसीद देवेश जगन्निवास किरीडिनं चक्रहस्तम् इच्छामि त्वान् द्रष्टुमहन्ततैव रूपेण चतुर्भुजेन सहस्रबाहो भव विश्वमूर्ते मै, प्रसन्नेन तवार्जुनेदम् रूपं परं दर्शितमत्मात्मात्मयोगात् तेजोमयौ विश्वमनन्तमाद्यम् यन्मे त्वदन्येन दृष्टपूर्वम् <coughs> न वेदयज्ञाद्ययनैर्न दानै न चक्रियार्भिर्न न चक्रियाभिर्न तपोभिरुग्रैः एवं रूपः शक्य अहनृलोके त्वदे द्रष्टं वदन्येन पुरुप्रवीर माते व्यतामाच विमूढभावक दृष्ट्वा रूपं गोरमि निद्रृम आत्मेदम् व्यापा व्यापीतिभिः प्रीतमनाः पुनस्त्वम् तदेव मे रूपमिदं प्रपश्य सञ्जय उवाच इदर्जुन उवासुदेवस्तथोक्त्वा स्वकं रूपं दर्शयामास भूय आश्वास्यामास च भीतमेनं भूत्वा पुनः सौम्य वपुर्महात्मा अर्जुन उवाच दृष्टेदं मानुषं रूपं वसौम्यं तव सौम्यं जनार्दन इदानीमस्मि सौवृत्तः सचेताः प्रकृतिं गतः श्रीभगवानुवाच सुदुर् सुदुर्दर्शमिदं रूपं द्र द्रष्टवानसि यन्म देवा अप्यस्य रूपस्य दर्शनकाङ्क्षिणक नाहौ वेदैर्न तपसा न दानेन न तेजया शक्य विधो द्रष्टुम् द्रष्टवानसि मा यथा भक्त्यार्जुन ज्ञातुं द्रष्टुं च तत्त्वेन प्रवे प्रवेष्टुं च परन्तप मत्कर्म मत्कर्म मत्परमः ङ्गवर्जितक निर्वेरैः सर्वभूतेषु यः समामेति पाण्डव ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्याया योगशास्त्रे श्रीकृष्णार्जुनसौवादे विश्वरूपदर्शनयोगो नाम एकादशोऽध्यायः सर्वधर्मान् परित्यज्य मामेकं शरणौ व्रज आगन्त्वा सर्वपापेभ्यः मोक्षयिष्यामि मा शुचः ॐ श्रीपरमात्मने नमः अथ द्वादशोऽध्यायः भक्तियोगः अर्जुन उवाच एवं सततयुक्ता ये भक्तास्त्वाम् पर्युपासते ये चाप्यक्षरमव्यक्तम् तेषां के योगवित्तमाः श्रीभगवानुवाच मया पेशमनो ये माम् नित्ययुक्ता उपासते श्रद्धया परयोपेताः ते मे युक्ततमा ये अव्यक्तं पर्युपासते सर्वद्रगमचिन्त्यञ्च गमचिन्त्यञ्च कूटस्थमचलन् ध्रुवम् सन्नियम् गेन्द्रियग्रामम् सर्वत्र समबुद्धयक ते प्राप्नुवन्ति मामेव सर्वभूतहिते रताः क्लेशोऽधिकतरस्तेषाम् अव्यक्ता सक्तचेतसाम् अव्यक्ताकिगतिर्दुःखम् देहबद्धिरवाप्यते ये तु सर्वाणि कर्माणि मयि संयस्य मत्पराः अनन्येनैव योगेन उपासते तेषामघं समुद्धर्ता मृत्युसंसारसागरात् भवामि न चिरात् पार्थ मय्यावेशित चेतसाम् मय्येव मन आधत्स्व मयि बुद्धिर्निवेशय निवसिष्यसि मय्येव अत ऊर्ध्वं न अत चित्तं समाधातुं न शक्नोषि मयि स्थिरम् अभ्यासयोगेन ततः मामिच्छाप्तुम् धनञ्जय अभ्यासेभ्य मत्कर्म परमो भव मदर्थमपि कर्माणि कुर्वन् सिद्धिमवाप्स्यसि अथै तदभ्यशक्तोऽसि कर्तुं मद्योगमाश्रितक सर्वकर्मफलत्यागम् ततः कुरु यतात्मवान् श्रेयो हि ज्ञानमभ्यासात् ज्ञानाध्यानौ विशिष्यते ध्यानात् कर्मफलत्यागक त्यागाच्छान्तिरनन्तरम् अद्वेष्टा सर्वभूतानां <coughs> मैत्रः करुण एव च निर्ममो निरहङ्कारः समदुःखसुखः क्षमे सन्तुष्टस्ततै योगी यतात्मा दृढनिश्चयग मध्यर्पितमनो बुद्धिः यो मद्भक्तः स मे यस्मान्नोद्विजते लोकः लोकान्नोद्विजते जयग हर्चामर्चभयोद्वेगैः मुक्तो यः स च मे प्रियग अनपेक्षुचिदक्षग उदासीनो गतौ यतः सर्वारम्भपरित्यागी यो मद्भक्तः स मे यो न ष्यति न द्वेष्टि दशोचति न काङ्क्षति भक्तिमान्यः स प्रियक समः च मित्रे च तथामानापमानयोः शीतोष्णसुखदुःखेषु समः विवर्जितक तुल्यनिन्दास्तु तेर्मौनि सन्तुष्टो येन केनचित् अनिकेतस्थिरमतिः प्रियो ये तु धर्म्यामृतमिदम् यथोक्तम् पद्युपासतेऽतिव मे तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्याया योगशास्त्रे श्रीकृष्णार्जुनसंवादे भक्तियोगो नाम द्वादशोऽध्यायक सर्वधर्मान् परित्यज्य मामेकं शरणौ व्रज अकन्त्वा सर्वपापेभ्यः मोक्षयिष्यामि मा शुचः